हरिः ओम्। अथ साम्बकृतं सूर्यस्तोत्रम्। साम्ब उवाच यदेतन्मण्डलं शुक्लं दिव्याह्याजर अव्ययं युक्तं मनोजवैरस्यैर्हारितैर्ब्रह्मवादिभिः आदिरेष हि भूतानां आदित्य इति संज्ञितः त्रैलोक्यचक्षुरेवात्र परमात्मा प्रजापतिः एष वै मण्डले ह्यस्मिन् पुरुषो दीप्यते महान् एष विष्णुरचिन्त्यात्मा ब्रह्मा चैष पितामहः रुद्र महेन्द्र वरुण आकाशं पृथिवी जलम् वायुः शशाङ्कः पर्जन्यो धनाध्यक्षो विभावसुः य एष मण्डले ह्यस्मिन् पुरुषो दीप्यते महान् एकः साक्षान् महादेवो वृत्रमण्डनिभः सदा कालो ह्येष महाबाहो निर्बोधत्पतिलक्षणः य एष मण्डले ह्यस्मिंस्तेजोभिपूरयन्महीम् भ्राम्यते ह्यव्यवच्छिन्नो वात्रेयोर्मृतलक्षणः नातः परतरं किञ्चिज्जतेषा विद्यते क्वचित् पुष्णाति सर्वभूतानि एष एव सुधामृतैः अन्तस्तानमेत् सदा जातीयांस्तिर्यग्योनिगतानपि कारुण्य सर्वभूतानि पासि त्वं च विभावसो श्रुत्रकृष्टन्धबधिरान् पुङ्गश्चापि तथा विभो प्रपन्नवत्सलो देव कुरुतो निरुजो भवान् चक्रमण्डलमग्नाश्च निर्धनाप्लायुषस्तथा प्रत्यक्षदर्शितं देव समुद्धरसि लीलया कामे शक्तिस्तु वेस्तोतुर्माता हुं रोगपीडितः स्तूयसे त्वं सदा देवैर्ब्रह्मा विष्णुशिवादिभिः ब्रह्मेन्द्र सिद्धगन्धर्वैरप्सरोभिः स्तुतिभिः किं पवित्रर्वा तव देव समीरितैः यस्य ते ऋग्यजुषाम्नात्रितयं मण्डलस्थितं ध्यानेना त्वं परं ध्यानं मोक्षद्वारं च मोक्षिणाम् अनन्ततेजसाख्योभ्यो ह्यचिन्त्याव्यक्तनिष्कलः यदयं व्याहृतं किञ्चित् स्तोत्रेऽस्मिन् जगतः पतिः आर्तिं भक्तिं च विज्ञाय तत्सर्वं ज्ञातुमर्हसि। जय जय श्री भविष्य पुराणे ब्राह्मे पर्वणि सप्तविंशाधिके शततमध्यायान्तर्गतं साम्बकृतं सूर्यस्तोत्रम्। श्री सूर्यार्पणमस्तु।